भक्तामरप्रणतमौलिमणिप्रभाणाम् मुत्योदहं तलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगाता वालम्बनं भवचले पततां जनानाम् यत्संस्तुतः सकलवाङ्मयतत्त्वबोधात् तुद्बुधभुक्तिपडिपि सुरलोकनाथैः स्तोत्रैर्जगत्रतयचित्तहरैरुतारैः स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् विनाभिविभूतार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्र बोहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्ये कहिच्छति जन सगसाग्रहीतुम् वक्तुं गुणान् गुणसमुद्र शशाङ्ककान्तान् कस्ते शमस्सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालभवनोतनक्रचक्रम् को वा तरीतुमलमम्बुनिदिम्बुजाभ्याम् सोऽहं तथापि तव भक्तिवसान्मुनीश कर्तुं स्तवं विगतशक्तिरभिप्रवर्तः प्रीत्यात्मवीर्यमविचार्य मृहीं मृगेन्द्रम् नाद्येदिगं निजशिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासदाम द्वद्भक्तिरेव मुगरी गुरुते फलान्माम् यत्को किल किल मतौ मधुरं विरौदी तच्चारुचूतकलिका निगरैकहेतुः ध्वस्तं सभेन भवसन्नति सन्निबद्धम् पापं क्षणाशयमुपैति शरीरपाजा आक्रान्तलोहमलिनीलमकेशमास् सूर्यां सुभिन्नमिव सार्वरमन्तकारम् मद्वेदिनादसवसं सवनं मयेत मारभ्यते तनुतियापि तव प्रसादात् चेतो हरिष्यति सतां नलिनीतलेषु मुक्ता फलत्युतिमुपैति ननूत बिन्दुः आस्तां सवस्तवनमस्तसमस्तदोषम् द्वत्सं कथापि जगतां तुरितानि हन्ति दूरे सहस्रकिरण गुरुते प्रभैव भस्माकरेषु जलजानि विगासभाञ्जी नाद्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टवन्तः दुर्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैहनात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र दोषमुपयाति जनस्य चक्षुः पीत्वा भयस्तशिरद्दुदिदुक्तसिन्धो चारं जलं जलनिते रसितुं गयिच्छेत् यैषान्तरागरुचिभिः परमानभिस्त्वम् निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवपृथिव्याम् यत्ते समानमपरं न हि रूपमस्ति वक्त्रं कोते सुरनरोरुहनेत्रधारी निःशेषनिर्जितजगत्रतयोपमानम् बिम्बं कलङ्कमलिनं गुणिसागरस्य यद्वासरे पवति पाण्डुपलासकल्पम् सम्पूर्णमण्डलशशाङ्ककलाकलाप सुप्रगुणास्त्रिभुवनं तव लङ्कयन्ति ये संश्रिता सृजगदीश्वरनाथमेकम् कष्टान्निवारयति सञ्जरतो यदेष्टम् चित्रं किमत्र यति ते धृतसाङ्गनाभि नीदं मनागपि मनो न विकारमार्गम् कल्पान्तकालमरुता चलिताचलेन किं मन्द्ररात्रिशिखरं चलितं कदासि निर्धूमभर्तिरभवर्जिततैलपूर कृष्णं जगत्त्रयमितं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपो भरस्वमिसिनाथ जगत्प्रकाशः
नास्तं कदाचिदुपयासि नराहु गम्य स्पष्टीकरोषि सकसायुगपज्जगन्ति नाम्बोदरो तरनिहृत्तमहाप्रभवः सूर्यादिसायि महिमासि मुनीन्द्रलोके नित्योदयं कलितमोहमहान्तकारम् गम्यं नराहुवदनस्य नवारितानां विभ्राजते तव मुखाच्वमनल्पकान्ति विद्योदयज्जगतपूर्वशशाङ्कबिम्बम् किं सर्वरीषु सजनाहि विवस्वदा वा युष्मन्मुखेन्दुतलितेषु तमस्सु नाथ निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलपारनम्रैः ज्ञानं यथा तव विपाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजो महामनुषु याति यथा महद्वं नैवं तु काशसकले किरणाकुलेऽपि मन्ये वरं हरिहरादयैव दृष्टा दृष्टे शिखेषु हृदयं द्ववितोषमेति किं विषिदेन भवता भुवि येन नान्यः कच्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि सदसो जनयन्ति पुत्रान् नान्यासुतं दोत्ममं जननी प्रसूदा सर्वादिशो ततदीपानि सहस्ररश्मिं प्राज्यवतिग्जनयति स्फुरदं सुजालम् वामामनन्ति मुनयः परमं पवित्र मादित्यवर्णममलं तमसः पुरस्तात् द्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रबन्तः द्वामव्ययं विभुमसङ्ख्यमसङ्ख्यमात्यं ब्रह्माण्डमीश्वरमनन्तमनङ्ककेतुं योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धत्वमेव विबुधार्चितबुद्धिबोधात् ध्वंसं करोषि भुवनत्रयशङ्करद्वा तादातितीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि दुभ्यं नमः त्रिभुवनादिहराय नाथ दुभ्यं नमः शीतलामलभूषणाय दुभ्यं नमः त्रिजगतपरमेश्वराय दुभ्यं नमः जिनभवोततितोषणाय को विस्मयोत्रयति नाम गुणैरशेषैः ध्वंसं श्रितो निरवकाशदयामुनीश दोषैरुपासविभुताशयजातगर्भैः स्वप्नान्तरेऽपि न गताचिदपीशदोषी उच्चैरशोकदर्शंश्रितमुन्मयूख मापातिरूपममनं भवतो नितान्तम् स्पष्टोल्लसत्किरणमस्ततमो विधानम् बिम्बं प्रभेरिव पयोदरपार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव कणकावदातम् बिम्बं वियद्विलसतं सुलतावितानम् तुङ्गोदयात्रिशिरसीव सहस्ररश्मे गुन्दावतासलसामरसारशोभम् विभ्राजते तव वपुकलदौतकान्तम् उच्चैकरारुदिनिर्जरवारिचार मुच्चैस्तटं सुरगिरेरिव जातकौभवम् सत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्तटिं सहितपाणकरप्रतापम् मुक्ताफलप्रकरजालविवृतशोभम् प्रज्ञाभयत्रजगद परमेश्वरत्वम् गम्भीरताररवभूरिगतिविभाग त्रैलोक्यलोकसुखसङ्गमभूतिदट्ट सद्धर्मराज जयघोषणघोषकर्तन् केतुन्दुभिर्ध्वनिते यशसप्रभाति
మందార సుందర మేరు సుపారిజాత సందానగాది కుసుమోత్తర వెష్టి రుద్ద గంధోత బిందు శుభమంద మరుత్రపాత దివ్యా దివ పదకే వసాంత దీర్ఘ సుంబత్ ప్రభా వలయ పూరి విభావి భూతే లోకత్రయే సుతిమదాంతిమాక్షి బంతి ప్రోజ్య దివాకర నిరంతర పూరి సంఖ్యా దీప్యా జయత్యపి నిశామమి సోమ సౌమ్యా స్వర్గాభవర్గమమాత విమాతనేశ సద్ధర్మతత్వ కథనైక పడుత్రలోక్య దివ్యత్వనిర్భవచేవి సదా సర్వ పాశా స్వభావ పరిణామ గుణ ప్రయోజ్య ఉన్నిత్రహేమ నవ పంకజ పుంజ కాంతి पर्युल्लसन्नगमयुवसिकाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र ततः पद्मानि तत्र विभुता परिकल्पयन्ति इत्थं यथा तव विभूतिरभूतिनिन्द्रः धर्मोपदेश नवतौ न तथा परस्य यातृप्रभादिनप्रप्रकटान्तकारा तातृकृतो ग्रहणस्य विगातिनोऽपि शोचन्मता विललिनोलकपोलमूल मत्तप्रमरनाथ विदितकोपम् ऐरावतापविमुक्ततमापदत्तम् दृष्ट्वा भयं भवतिनो भवतात्रितानाम् बिन्ने बहुमुखकललुजलसोनिदात मुक्ताफलप्रकरभूषितभूमिभाग भक्तक्रमक्रमगतं हरिणाति गोपी नाग्रामधिक्रमेकाकललं सृजन्ते कल्पान्तकालभवमोततवन्निकल्पम् दावानलं ज्वलितमुज्ज्वलं पुल्लिङ्गम् विश्वं जिगत्तुमिव सम्मुखमापतन्तम् द्वन्नामकीर्तनजलं समयतशेषम् रक्तेशनं समतकोकिलकण्डनीलम् क्रोधोत्तनत्पणिनमुत्पणमापतन्तम् आग्रामधिक्रमयुगेन निरस्तसङ्गः द्वन्नामनाकदमनी तुर्यं सुपुंसः बलवतुरङ्गगजगर्जितभीमनाथ माजौ बलं बलवतामभिभूपतीनाम् उद्यजीवाकरमयूवसिकाभविष्टम् द्वत्कीर्तनातमविगापितामुपैति गुन्दासभिन्नगजसोनितवारिवाग वेगावतारतरणागुरयोगभीमे युद्धे जयं विजितदुर्जये भट्टा द्वन्पादपङ्कजवनाश्रयिनो लभन्ते अम्बोहितौ सुपितभीषणनक्रचक्र पाटीनपीठपयतोल्पडवाडवाग्नौ रङ्गतरङ्गशिखरस्थितयानगात्रा त्रासं विहाय भवत स्मरणात्रजन्ति उद्भूतभीषणजलोदरपारकृष्णा शोचां दशामुपगताजितजीविदासाः द्वद्भागपङ्कजदशोमृतिदेखा मर्या भवन्मकरजतुल्यरूपाः आपादकण्डमुरुसाङ्गलवेशिदाङ्ग गाढं मृगन्निगलकोटिनिकृष्टजङ्गः द्वन्नाममन्त्रमनिशं मनुजात्मरतः सत्यस्वयं विगतबन्धभया भवन्ति मत्तत्रिपेन्द्रमृगराजतवाननाथी सङ्क्रामवारिमहोत्तरबन्धनोत्तम् दद्यासुनाथमुपयाति भयं वियेव यस्तावकं तममिमं मतिमानदीये स्तोत्रं सरं तव जिनेन्द्रगुणैर्निबद्धां भक्त्या मया रुचिरवर्णविचित्रपुष्पां तज्जयनो इह कण्डकगामजस्रं तं मानतुङ्गमवता समुपैति लक्ष्मीः इति मानतुङ्गाचार्यविरचितभक्तमरस्तोत्रं सम्पूर्णम्।